भागवत उद्धवे प्रकृते वनं द्वारवत्यां किं करोत् भगवान् भूतभावनः ब्रह्मशापोपसंसृष्टे स्वकुले यादवर्षव प्रेयसीं सर्वनेत्राणां तनुं न कथमत्यजत् प्रत्याकष्टं नयनमबला यत्र लग्नं न शेको कर्णाभिष्टं न सरसि यतो सतामात्मलग्नं यच्छ्रीर्वाचां जनयतिरतिं किं न मानं कवीनां दृष्ट्वा जश्नैरथगतं यच्च तत्साम्यमीयुरसुरुवाच दिवुभवन्त्यनिक्षे च महोत्पातान् समुत्तदान् दृष्ट्वा सीनान् सधर्मायां कृष्णप्राह यदूनदम् एते घोरा महोत्पाता द्वारवत्यां यमकेतवा मुहूर्त विनास्तेयमत्र नो यदुपङ्गवा स्त्रियो बालास वृद्धाश्च शङ्खोद्वारं यन्ति द्वा वयं प्रवासं यश्यामो यत्र प्रत्यक्सरस्वती तत्रावशिच्य शुचय उपोष्य सुसमाहिता देवता पूजयिष्याम स्नपनालेपनार्हणे ब्राह्मणास्तु महाभागन् कृतस्वस्तेना वयं गोविहिरण्यवासोभिर्गजास्वरतविस्मभिः विधिरेशयरिष्टघ्नो मङ्गलाय नमोत्तमं देवद्विजगवां पूजा भूतेषु परमो भव इति सर्वे समाकर्ण्य यद्वृद्ध्वामदद्दुषा नाथे दिने विरत्तिर्य प्रवासं प्रियव्रतै तस्मिन् भगवतादिष्टं यद्देवेन यादवः चक्रोः परमया भक्त्या सर्वश्रेयोपबृंहतं ततस्तस्मिन् महापानं पपरमेरेयकं मदोदिष्टविभ्रंशतदियो याद्रवेर्वश्यते मतिः महापानाभिमत्तानां वीराणां तृप्तचेतसां कृष्णमाया विमूढानां सङ्कर्षसमानुभो योधोक्रोधसंरब्धा बेलायामाततायिना धनुर्भेरसभिर्भल्ले गदा विस्तोमरष्टभिः पतत्पताकै रथकुञ्जरादिभिः खरोष्टगोभिर्महिषैरनिरपि मदा समेत्या स्वतरे सुद्रमदानयस्वरे तद्भिरवद्विपावने प्रद्युन्म साम्बो यदुरूढमत्सरा अक्रूरभोजा वनिरुद्धसात्विकी समुद्रसङ्ग्रामजतो सुधारणो गदो सुमित्रा श्रुतो समय्यो अन्ये च येवे निषठोल्मकादय सहस्रजच्छत जदभानमख्या अन्योन्यमासाद्य मदान्धकारता जगनुर्मुकन्देन विमोहिता वृषं दाशारविष्णं नकमोजहात्वता मध्वरवदामातृसूरसेना विसर्जनाकुकुराकुन्तयश्च मिथस्ततस्तेत विसर्ज्य सौरधं पुत्रायुधश्च पितृभिर्भ्रातृभिश्च स्वस्त्रीयदोहित्र पितृभ्यमातुले मित्राणि मित्रे स्वहृदयस्वद्भ्य ज्ञाते स्वज्ञातय एव मूढा शरीरेषु क्षीयमाणेषु भज्यमानेषु धन्वसु शस्त्रेषु क्षीयमाणेषु मुष्टिभिर्जिव्यरेकगा मता वज्रकल्पाय वनपरिघामुष्टनावृता जगृन्वशस्ते कृष्णस्य कृष्णेन भार्यमाणास्तुतं च ते प्रत्यनीकं मन्यमाना बलभद्रं च मोहिता हन्तं कृतयो राजन्नापन्नाततायिनः अथ तापि संक्रुद्धा वद्यम्यकुरुनन्दना एरकामष्टपरिगो जन्तो जग्नतुर्यधि ब्रह्मशापोपसृष्टानां कृष्णमायावृतात्मनां स्पर्धा क्रोधः क्षयं निन्ने वेणभोग्निर्यथावनम् एवं नष्टेषु सर्वेषु कुलेषु स्वेषु केशव अवतारितो भुवो भारो इति मेनैव शेषतः रामः समुद्रवेलायां योगमास्थाय पौरुषं दत्याजलोकं मानुष्यं संयोज्यात्मानमात्मनि रामनिर्याणमालोक्य भगवान् देवकी सुधा निःश्राद्धरोपस्थे तृष्णिमासाद्य पिप्पलां बिभ्रचतुर्भुजं रूपं राजष्णो प्रभया स्वयादिशोभितिमराकुर्वं विधूम इव पावकः श्रीवत्साङ्गं घनश्यामं तप्ताहाटकवर्चसं कौशेयाम्बरयुग्मेन परिवीतं सुमङ्गलं सुन्दरस्मितवक्त्राब्जं नीलकुन्तलमण्डितं पुण्डरीकाभ्रामाक्षं स्फुरन्मकरकुण्डलं कटिसूत्रब्रह्मसूत्र किरीटकडकाङ्गदेहारनूपुरमद्राभिः कौस्तवेन विराजितं वनमाला परीताङ्गं मूर्तिमद्भिर्नजायुधे कृत्वोरौ दक्षिणे पादमासीन् आसीनं पंकजारुणं मुशलावशेषाय खण्डकृतेश्वरलब्धगोचरा मेघस्याकारं तच्चरणं बभ्यादं मृगसङ्कया चतुर्भुजं तं पुरुषं दृष्ट्वा सकतकल्पषा भीतपपादसरसा पादयोरसुरद्विषः अजानता कृतपदं पापेन मधुसूदन क्षन्तुमर्षि पापस्य उत्तमश्लोकमेनघा यस्यानुस्मरणं नृणम् अज्ञानध्वान्तनाशनं वदन्ति तस्य देविष्णु मया साधुं कृतं प्रभो तन्माशोजि वैकुण्ठ पाप्मानं मृगलब्धकं यथा पुनरहं त्वेवं न कुर्यां सदनिक्रमं यस्यात्मयोगरचितं नवदुर्विरञ्च रुद्रादयो श्रितनया पदयो गिराम्बे तन्मायापि तदिष्ट एतदिञ्ज्वा किं दृश्यते वयमसद्गतयो गृणीमः श्रीभगवानुवाच माभैर्जरे त्वमुत्तिष्ठ काम एष कृतो हिमेयाहि त्वमदनुज्ञातः स्वर्गं सुकृतिनां पदं कैत्यादिष्टो भगवता कृष्णेनेच्छा शरीरिणा त्रिपरिक्रम्य तं नत्वा विमानेन दिवं यो दारुककृष्णपदवी अन्नुच्छन्यदिगम्यतां वायुं तुलसिकामोद माघ्रायाभिमुखं ययो तं तत्र तिग्म्यद्विराधे वृतं यश्वत्तमूले कृतकेतनं परिं स्नेहप्लदात्मा निपातपादयो रथादवप्लश्य सवास्पलोचना अपश्यतस्त्वच्चरणाम्बुजं प्रभो दृष्टिपनष्टा तमसि प्रविष्टा दिशो न जाने न लभे च शान्तिं यथा न छायामुडुपे प्रनष्टे इति ब्रुवति सूते वै यथो गरुडलाञ्छनः खमत्पपात राजेन्द्र शाश्वतध्वजो दीक्षतः तमन्नो गच्छन् दिव्यानि विष्णुप्रहरणानि च तेनातिविस्मृतात्मानं सूतमाह जनार्दनान् गच्छद्वारवतीं सूत ज्ञातीनां निधनं यतः शङ्कर्षणस्य निर्याणं बन्धुभ्यो ब्रूहिमद्दशां द्वारकायां जनस्थेयं भवद्भिश्च सुबन्धुभिः मया त्यक्तां यदुपुरीं समुद्रप्लाविष्यति स्वं सम्परिगृहं सर्वे आदाय पितरौ जनाः अर्जुनेनाविधा सर्व इन्द्रप्रस्थं समिष्यतः त्वं तु मध्यमास्थाय ज्ञाननिष्ठापेक्षकः मन्माया
रचनामेतां विज्ञायोपशमं व्रज इत्युक्तस्तं परिक्रम्य नमस्कृत्य पुनः पुनः तत्पादौ श्रीष्णुपादाय धर्मनापरयो पुरीं जय श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायाम् एकादशस्कन्धत्रिंशोऽध्यायः श्री राधाकृष्णचरणार्पणमस्तु। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। अवतारो हरिर्योऽयं कीर्तयेदन्वं नरः संकल्पास्तस्य सद्यन्ति स याति परमां गतिम्। ओं नमो भगवते वासुदेवाय। एकत्रिंशोऽध्यायः श्रीशुकवाच अथ तत्रागमद्ब्रह्मा भवान्या च समं भवः महेन्द्रप्रमुखादेव मुनिः सप्रजेश्वरा पितरः सद्गन्धर्वा विद्याधरमहोरगा चारणार्यक्षरक्षांसि किन्नराप्सरसोद्विजः द्रष्टुकामा भगवतो निर्याणं परमोत्सुकाः गायन्त्यश्च गणन्त्यश्च शौर्ये कर्माणि जन्म च बभ्रुशुपश्वर्षाणि विमाना बलिबन्धव कुर्वन्तः सङ्कुलं राजन् भक्त्या परमयायुता भगवान् पितामहं वीक्ष्य विभूतिरात्मनो विभो संयोज्यात्मनिजात्मानं पद्मनेत्रेण मीलयत् लोकाभिरामां सुतनं धारण ध्यानमंगलम योगधारणयाग्नेया दग्ध्वा धामाविशस्वकं द्विविदन्धयो पेतु समनसच्चकात् सत्वं धर्मो दधिर्भूमे कीर्ति श्रेष्ठानुतं यो देवादयो ब्रह्ममख्या नवशन्तं सुधामनि अभिज्ञातगतिं कृष्णं ददृशश्चात् विस्मिताः सौदामन्यथाकाशे यान्त्यायत्वा प्रमण्डलं गतिर्न लक्ष्यते वर्तेस्तथा कृष्णस्य दैवते ब्रह्मरुद्रादयस्ते तु दृष्ट्वा योगगतिं हरे विस्मितास्तां प्रशंसन्त स्वं स्वं लोकं योस्तदा राजन् पश्यतनभ्रजननाप्येह माया विडम्बनमवेहि यथा नटस्य सृष्ट्वात्मनेदमनविश्य विहत्य चान्ये संहृत्य चात्ममहिमो परतशास्ते मर्त्येन योगुरुसदं युवलोकनीतं त्वां चानयच्छरणदः परमाश्रितग्धं जज्ञेन्तकान्तमपगमीशमशावनीश किं स्वावनेश्वरनयन् मृगयं सदेहं तथाप्यशेषस्थितिः सम्भवाप्ये स्वनन्यहेतुर्यदशेषशक्तिः नैच्छत्प्रणेतुं बभरत्र शोषितं मर्त्येन किं स्वस्थगतिं प्रदर्शयन् एतां प्रातरुत्थाय कृष्णस्य पदिं प्रां प्रेतकीर्तयेद्भक्त्या तामेवाप्नोत्यनुत्तमाम् दारुकोद्वारकामेत्य वसुदेवोग्रसेनयो भरत्वाचरणावस्थेन्यसञ्चत् कृष्णविच्युत कथयामास निधनं विष्णीनां कृष्णसो नृपः तत्सुक्तोद्विग्नहृदया जनाः शोकविमर्चिता तत्र स्मधुरता जग्मो कृष्णविश्लेषविफला वृषभसेते यत्र ज्ञातविघ्नताननं देवकीरोहिणी चैव वसुदेवस्तथा सदो कृष्णनामावपश्यन्ते शोकार्ताभिजयस्मृतिं प्राणाश्चाभिजयस्तत्र भगवद्विरहातुरा उपगुह्य प्रदेशतात् जत्तामारुढः स्त्रियः रामपत्न्यश्च तद्देहम् उपगुह्याग्निमावशन् वसुदेवपत्न्यस्तद्गात्रं प्रद्युम्नादीन् हरिष्णसा कृष्णपत्न्यो वशन्नग्निं रुक्मिण्याद्यास्तदात्मका अर्जुनप्रिय सहसख्यो कृष्णस्य विरहातुरः आत्मानं सान्त्वयामास कृष्णगीते सदुक्तिभिः बन्धूनां नष्टगोत्राणाम् अर्जुनः साम्प्रदायिकां हतानां कारयामास यथा वदनपूर्वश द्वारकां हरणातिक्तां समुद्रोप्लाव्यक्षणात् वर्जयित्वा महाराज श्रीमद्भगवतालयं नित्यं सन्निधस्तत्र भगवान् मधुसूदनः स्मृत्याशेषः सवारं सर्वमङ्गलमङ्गलं श्रीबालवृद्धनादाय हरिशेषां धनञ्जय इन्द्रप्रस्थं समावेश्य वज्रं तत्राभिषेचयत् श्रुत्वा स्वयद्वदं राजन् अर्जुनान्ते पितामह त्वां शुभंशधरं कृत्वा जग्मो सर्वे महापदं त एतद्देवदेवस्य विष्णो कर्माणि जन्म च कीर्तये श्रद्धयामर्त्य सर्वपापे प्रमुच्यते तं हरिर्भगवतो रुचिरावतार वीर्याणि बालचरितानि च सन्तमानि अन्यत्र चेह च शतानि गणन्मनुष्य भक्तिं परां परमहंसगतो लभेत। श्रीमद्भागवते महापुराणे वैयासख्याम् अष्टादशसहस्रायां पारमहंस्यां संहितायाम् एकादशस्कन्धे एकत्रिंशोऽध्यायः श्रीराधा गोविन्दचरणार्पणमस्तु। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। अवतार हरेर्योऽयं कीर्तयेदन्वहं नरः संकल्पास्तस्य सिद्ध्यन्ति स याति परमां गतिम्। वासुदेवाय कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। श्रीमद्भागवत महापुराणं द्वादशस्कन्धः प्रथमोऽध्याय राजोवाच स्वधामानुगते कृष्णे यद्वंशविभूषणे कश्यवंशो भवद्पृथिव्याम् एतदाचक्षु मे मुने श्रीशुकवाच योऽन्त्यः परञ्जयो नाम भाव्यो बाह्यद्रथो नृप तस्यामात्यस्य सुनको हत्वा स्वामिनमात्मजां प्रद्योतसंज्ञ राजानं कर्ता यत्पालकः सदा विशाखयूपस्तत्पुत्रो भविता राजकस्तथा नन्दिवर्धनस्तत्पुत्रः पञ्चप्रद्योतना इमे अष्टत्रिंशोत्तरशतं भोक्ष्यन्ते पृथिवीं नृपा शशुनाकस्ततो भाव्य काकवर्णस्ततः क्षेमधर्मा दशशतः क्षेत्रज्ञ क्षेमधर्मजा विदिसार सुदत्तस्य जातशत्रुर्भविष्यति दर्भकस्तत्सदोभावि दर्भकस्याजयस्मृतः नन्दिवर्धनाजेयो महानन्दीसुतस्तदा शशुनाकवशेवेते षष्ठोत्तरशतत्रयं समाभोक्ष्यन्ति पृथिवीं कुरुश्रेष्ठकलो नृपः महानन्दीसदो राजन् शूद्रिगर्भोद्भवो बली महापद्ममधेकश्चिन्नन्दः क्षत्रविनाशके ततो नृपा भविष्यन्ति शूद्रप्रायस्तधार्मिकाः स एकच्छत्रां पृथिवी मनोल्लङ्घितशासनः
सा शिष्यति महापद्मो द्वितीय इव भार्गवः तस्य चाष्टो भविष्यन्ति समाल्य प्रमुखा सुधाः य इमां भोक्ष्यन्ति महिं राजान् स्म सदं समाः नवरन्दान् द्विजः कश्चित् प्रपन्नानोद्धरिष्यति तेषामभावे जगतिं मौर्यां भोक्ष्यन्ति वै खलु स एव चन्द्रगुप्तं वे द्विजो राज्येऽभिषिच्यते तत्सतो वारिसारस्तु ततश्चाशोकवर्धनः श्वेषा भवतातस्य सङ्गतस्वेषस्ततः शालिशुकस्ततस्तस्य सोमशर्मा भविष्यति शतधन्वा तदस्तस्य भविता तद्बृहद्रथः मौर्या ये ते दशनृपा सप्तत्रिंशत्शतोत्तरं समाभोक्ष्यन्ति पृथिवीं कलो कुरुकुलोद्वः हत्वा बृहद्रथं मौर्यं तस्य सेनापति कलो पुष्यमित्रस्तु संगाहं स्वयं राज्यं करिष्यति अग्निमित्रस्ततस्तस्मात् सज्जेष्ठोत भविष्यति वसुमित्रो भद्रकश्च पुलिन्दो भविता ततः ततघोषस्ततस्तस्मात् वज्रमित्रो भविष्यसि ततो भागवतस्तस्मात् देवभूतिरिति श्रुतः शृङ्गादशीति भोक्ष्यन्ति भूमिं वर्षशताधिकं तथा कण्वार्यां भूमिर्यास्यत्यल्पगुणान् नृप शृङ्गं हत्वा देवभूतिं कण्णो मात्यस्तु कामिनां स्वयं करिष्यति राज्यं वसुदेवो महामतिः तस्य पुत्रस्तु भूमिस्तत्रस्य नारायणस्वतः नारायणस्य भविता सुशर्मा नाम विश्रुतः काण्वायना मे भूमिं 44 त्रीणि भोक्ष्यन्ति वर्षाणां च कलो युगे हत्वा काण्यं सुशर्माणां तद्वृत्तो वृषलो बलिः गां भोक्ष्यन्तरिन्धजातीय क्वचे कञ्चित् कालमसत्तमः कृष्णनाम तद्भ्राता भविता पृथिवीपतिः श्रीशान्तकर्णसत्पुत्र पौर्णमासस्तु तत्सदा लम्बोदरस्तु तत्पुत्रस्तस्मात् चेबिलको नृप मेघस्वादेश्च बिलकात् तमानस्तु तस्य च अनिष्टकर्मा हालेयस्थलकस्तस्य चात्मजा पुरीशभीरुस्तत्पुत्रस्ततो राजासनन्दनः चकोरो बभो यत्र शिवस्वातिरिन्दम तस्यापि गोमतीपुत्र पुरीमान् भविता ततः मेधहस्रा शिवस्कन्दो यज्ञश्रीस्तत्सतस्ततः विजयस्तत्सदो भ्राव्यश्चन्द्रविज्ञसुलोमभिः एते त्रिंशन्नृपतयश्चत्वार्यब्दशतानि च षट्पञ्चाशच्च पृथिवीं भोक्ष्यन्ते गुरुनन्दन सप्तभीरा आवभृत्या दशगर्ध विनोदृपा कङ्का षोडशभूपाला भविष्यन्ति तुलोलुपा तदष्टो यवनाभाभ्याश्चतुर्दशदर्शकृकाः भूयो दशगरुण्डाश्च मौना एकादशे वधू एते भोक्ष्यन्ति पृथिवीं दशवर्षशतानि च नवाधिकां च नवतिं मौना एकादशक्षतिं भोक्ष्यन्त्यब्दशधन्यङ्ग त्रीणि तैः संस्थिते तमः किलकिलायां नृपतयो भूतनन्दोदभङ्गिरे शिशुनन्दश तद्भ्राता यशो नन्दी प्रवीरक इत्येते वर्षशतं भविष्यन्ति कानि षट् तेषां त्रयोदशशता भविता रश्यवान्विका पुष्पमित्रो राजन्यो धर्मित्रोष्य तथैव च एककाला मे भूपा सप्तान्ध्रा सप्तकोसला विदूरपतयो भाव्या निषेधास्तत एव हि मागधानां तु भविता विश्वस्फूर्जिपुरञ्जयः करिष्यत्य परोवर्णान् पुलिन्दय यदमुद्रकान् प्रजाश्च ब्रह्मभूयिष्ठा स्थापयिष्यति धर्मदेवीरिवान् शत्रमत्स्याद्य पद्मवत्यां सभैपुरीः अनुगङ्गां प्रयागं गुप्तां भोक्षति मेदिनीं सौराष्ट्रवन्त्या वीराश्च शूरा अर्बुदमालवाः व्रात्याद्विजा भविष्यन्ति शूद्रप्राया जनाधिपा सन्दोष्टं चन्द्रभागां कौन्तीं काश्मीरमण्डलं भोक्ष्यन्ति शूद्रा व्रात्याद्या म्लेच्छाश्च ब्रह्मवर्चसा तुल्यकाला इमे राजन् म्लेच्छप्रायाश्च भूभृता एते धर्मा नृतपरा फल्गोदास्तीव्रमण्यदा स्त्रीबालौगद्विजघ्नाश्च परधारधनादृताः उदितास्तमितप्राय अल्पसत्त्वाल्पकायुष असंस्कृता क्रियाहीना रजसा तमसा वृता प्रजास्ते पक्षे यस्यन्ति म्लेच्छा राजन्यरूपिणः तन्नाथास्ते जनपदास्तत्शीलाचारवादिना अन्योन्यतो राजवश्च क्षयं यास्यन्ति पीडिता श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां 12 स्कन्धे प्रथमोऽध्यायः श्री राधाकृष्णचरणार्पणमस्तु। कृष्णाय वासुदेवाय हरे परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। अवतारो हरेर्योऽयं कीर्तयेदन्वहं नरः संकल्पास्तस्य सद्यन्ति स याति परमां गतिम्। ओं नमो भगवते वासुदेवाय। द्वितीयोऽध्यायः श्रीशुकवाच ततश्चानदिनं धर्मः सत्यं शौचं क्षमादया कालेन बलिनः राजन्यक्ष्यन्तो बलं सुदेमत्वमेव कलोर्णां जन्माचारगुणोदयः धर्मन्यायव्यवस्थायां कारणं बलमेव हि दाम्पत्ये विरुचर्हैर्मायैव व्यवहारिके स्त्रीत्वे पुंसे चैरतिर्विप्रत्वे सूत्रमेव हि लिङ्गमेवाश्रमख्याता वन्योन्यापत्यकारणम् आवृत्यान्याय दौर्बल्यं पाण्डित्ये चापलं वचः अनाट्यते वासदत्वे साधुत्वे दम्भ एव च स्वीकारेव चोद्वाहि स्नानमेव प्रसादनं दूरे बाह्यथं बार्यनं तीर्थं लावण्यं केशधारणम् अधरं व्रता स्वार्थ सत्यत्वेधाष्टमेव हि दाक्ष्यं कुटुम्बभरणं यशोर्थे धर्मसेवनम् एवं प्रजाभिदुष्टाभिराकीर्णे क्षतिमण्डले ब्रह्मविक्षत्रशूद्राणां यो बली भविता नृप प्रजा हि लब्धराजन्ये निर्गेणे दशधर्मभिः आच्छन्नदारतमणियाश्यन्ते गिरिकाण्डं शाकमूलमशक्षौद्र फलपुष्पाष्टभोजना अनावृष्ट्या विनक्ष्यन्ते दुर्भिक्षकरपीडिता शीतवाता तपप्रावृढ हिमेरन्योन्यता प्रजा क्षत्रभ्यां व्याधिभिश्चैव सन्तप्तश्चेत चिन्तया
ते षड्विंशतिवर्षाणि परमायुकलो नृणां क्षीयमाणेषु देहेषु देहिनां कलिदोषदा वर्णाश्रमदां धर्मे नष्टे वेदपतिर्नां पाखण्डप्रचुरे धर्मे दस्य प्रायसु राजसु चौर्यानतवृद्धाहिंसा नानावृत्तिषु शूद्रप्रायेषु वर्णेषु छागप्रायासु धेनुषु गृहप्रायेष्वसा गृहप्रायेष्वाश्रमेषु यौनप्रायेषु बन्धसु अणप्रायेषु औषधीषु शमीप्रायेषु स्थाश्नसु विद्युत्प्रायेषु मेघेषु शून्यप्रायेषु सद्मसु इत्थं कलोगदप्राय जने च खरधर्मणि धर्मत्राणाय सत्त्वेन भगवान् अवतरिष्यति चराचरगुरोर्विष्णुरीश्वरस्याखिलात्मनः धर्मत्राणाय साधूनां जन्मकर्मापनत्ते सम्भलग्राममुख्यस्य ब्राह्मणस्य महात्मनः भवने विष्णुईश्वरः कल्किः प्रादुर्भविष्यति अश्वमारुह्य देवदत्तं जगत्पति आसेनासाधुतमनम् अष्टैश्वर्यगुणान्वितः विचरन्नाशनाक्षोण्यं हेन प्रतिमद्युतेन पिलङ्गच्छदोदश्यन् कोटिसौनिहनिष्ठति अथ तेषां भविष्यन्ति मनांसि वशदानिते व्यासुदेवाङ्गरागाति पुण्यगन्धानिलस्पृशं पौराजानपदानां वे हदेष्वक्लतश्च भो तेषां प्रजापसर्गाश्च स्तुभिष्टसम्भविष्यति वासुदेवे भगवती सत्त्वमूर्तोदिस्थिते यदावतीर्णो भगवान् कल्किर्धर्मपतिर्हरि कथं भविष्यति तदा प्रजासुतिश्च सात्विके यदा चन्द्रश्च सूर्यश्च यथा तिश्च बृहस्पति एकरासुतमेष्यन्ति तदा भवति तत्कृतं ते येति न वर्तमाना ये भविष्यन्ति च पार्थवा ये त उद्देशतः प्रोक्ता वशीयां सोमसूर्य आरभ्य भगवतो जन्म यावनन्दाभिषेचनम् एतद्वर्षसहस्रं तु शतं पञ्चोदशत्रं सप्तर्षीणां तयो पूर्वो दृश्यते उदितो दिवे तयोस्तु मध्ये नक्षत्रं दृश्यते यत्समं निशीतेने वर्षयो युक्तास्तष्ठन्यब्दशतं नृणां ये त्वदीयदुजाकाले अधुना चाश्रुतामघा विष्णुर्भगवतो भानो कृष्णाख्योऽसोदवं गतः तदा विशतकलिर्लोकं पापे यद्रमते जनः यावत्सपादपद्माभ्यां स्पृशन्नास्ते रमापति तावत् कलिर्वे पृथिवीं पराक्रान्तं नतानाशकन् यदा देवर्षयः सप्तमघासु विचरन्ति तदा प्रवृत्तशोकलिर्द्वादशाब्दशतात्मका यदा मघाभ्यो यास्यन्ति पूर्वसाढं महर्षयः तदा नन्दात् प्रवृत्त्येष कलिवृद्धं गमिष्यति यस्मिन् कृष्णो दिवं यातस्तस्मिन्नेव सदाति प्रतिपन्नं कलियुगम् इति प्राहुपरावधा दिव्याब्दानं सहस्रान्ते चतुर्धेतु पुनः कृतं भविष्यति यदार्णां मन आत्मप्रकाशकम् इत्येष मानवो वंशो यथा संख्याते भुवि यथा विक्षूद्रविप्राणां तास्ता गेया युगे युगे एतेषां नाम लिङ्गानां पुरुषाणां महात्मनां कथामात्रावशिष्टानां कीर्तिरेव सदा भुवि देवापेशंत नोर्भ्राता मरुश्चेक्ष्वाकुवंशजा कलापग्राम आसाते महायोगबलान्वितो ताभिहेत्य करेरन्ते वासुदेवानुशक्षतो वर्णाश्रमयुतं धर्मं पूर्ववत् प्रतिशतः कृतं ते त्वाद्वापरं च कलश्चेते चतुर्युगम् अनेन क्रमयोगेन भुवि प्राणिषु वर्तते राजन्नेति मया प्रोक्ता नरदेवस्तथा परे भूमौ ममत्वं कृत्वान्ते हित्वे मां निधनं गताः कृणिभिड्भस्मसंज्ञान्ते राजन्नाम्नोऽपि यश्च च भूतद्यत्तत्कृते स्वार्थं किं वेद नरयोतः कथं सेयमखण्डाभू पूर्वे मे पुरुषे तदा मत्पुत्रस्य च पौत्रस्य मत्पूर्वा वंशज तेजोवन्नमयं कायं गृहीत्वात्मतया बुधा महिं ममतया चोभो हित्वान्ते दर्शनागताः ये ये भूपतयो राजन् भृञ्जन्ति भवमोजसा कालेन ते कृता सर्वे कथा मात्रा कथासु च जयश्रीमद् भागवते महापुराणे पारमहंस्यां संहितायां द्वादशस्कन्धे द्वितीयोऽध्यायः श्रीराधाकृष्णचरणार्पणमस्तु कृष्णाय वासुदेवाय हरे परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः अवतारो हरेर्योऽयं कीर्तयेदन्वहं नरः संकल्पास्तस्य सिद्ध्यन्ति स याति परमां गतिम् ओं नमो भगवते वासुदेवाय तृतीयोऽध्याय श्रीशुकवाच दृष्ट्वात्मनि जयव्यग्रान् नृपान् सतिभूरियम् अहोमापजिगीषन्तो मृत्युकीर्तनकान् नृप कामेषु नरेन्द्राणां मोघश्चाद्विदुषां वे येन पेनोपमे पिण्डे योति विश्रम्भितां नृपः पूर्वं निर्जित्य षड्वर्गं जेष्यामो राजमन्त्रणः ततः सचिव पौराप्तकरीन्द्रानश्च कण्टकान् एवं क्रमेण जेष्यामः पृथिवीं सागरमेखलाम् इत्याशावद्रद्या न पश्यन्त्यन्तिकेन्तकं समुद्राभरणां जत्वा मां विशन्त्यब्धिमोजसा कियदात्मजेस्त्येतन्मुक्तिरात्मजेखलं यां विसृज्यैव मनवस्तत्सुताश्च क्रुद्ध्वा यथा यथा गतं युद्धे तां मां जेष्यन्त्यबुद्ध्यः मत्कृते पितृपुत्राणां भ्रातॄणां चापि विग्रहः जायते या सदां राज्ये ममताबद्धचेतसां ममेवेयं मही कृत्स्ना न ते मूढेति वादिनः स्पर्धमानमिदोग्नन्ति मियन्ते मत्कृते नृपा पृथुपुरभागाधिर्नवशो भारतोऽर्जुन मान्धाता स गुरो राम खड्वाङ्गोदुन्दुहारगो तृणबिन्दुर्यातिश्च सर्यातेशान्तनुर्गया भगीरथ कुवलयाश्व ककुत्सोनेषदो नृगः हिरण्यकशिपुर्वृत्तो रावणो लोकरावणः नमुची शम्बरो भौमो हिरण्याक्षो ततारक अन्ये च भवोदैत्या राजानो ये महेश्वरा सर्वे सर्वविधशूरा सर्वे सर्वजतोजतः ममतां मय्य वर्तन्त कृतोच्चेर्मर्त्यधर्मिणः कथावशेषा कालेन यकृतार्था कृता विभो कथा इमास्ति कथता महीयसां विताय लोकेषु यश परेषां विज्ञानवैराग्यविवीक्ष्या विभो वचो विभूतिर्न न तु पारमार्थ्यं यदुत्तमश्लोकोणानुवाद सङ्गीयते वीक्षणमङ्गलग्नः तमेव नित्यं शृणुयादमीक्षणं कृष्णे मलां भक्तिमभीप्समानः राजोवाच केनोपायेन भगवन् कलिर्दोषान् कलो जना विधमश्यन्त्युपचतांस्तन्मे ब्रूहि यथा मुने
युगानि युगधर्माश्च मानं प्रलयकल्पयो कालस्येश्वररूपस्य गतिं विष्णुर्महात्मनः श्रीशुकवाच कृते प्रवर्तते धर्मशतस्पात्तजनेर्दता सत्यं दयातबोधानम् इति बाधाभिभो सन्तुष्टा करुणा मैत्रा शान्ता दान्ता सदिक्षव आत्मा रामा समुद्रशा प्रायशः श्रवणाजनाः त्रेतायां धर्मपादानां तुर्यां सोह्यते शनै अधर्मपादैरनत हिंसा सन्तोषविग्रहे तत्क्रियातपोनिष्ठा नाथ हिंसानलम्बडा त्रैवर्गिका स्त्रैवृद्ध्या वर्णा ब्रह्मोत्तरं नृपा तपः सत्यदयादाने स्वर्धेम सिद्धापरे हिंसास्तुष्ट्य नृतद्वेषे धर्मस्याधर्मलक्षणे अशस्विनो महाशाला स्वाध्यायध्यनिरताः आढ्याकुटुम्बिनो यष्टा वर्णाक्षत्रदयोत्तरा कलौ तु धर्महेतूना तुर्यांशो धर्महेतुभिः एदमाने क्षीयमाणयो यन्ते येषोऽपि विनङ्क्षति तस्मिल्लब्धा दुराचारा निर्दया शुष्कवैरिणः दुर्भाद् भूरितर्षाश्च ददृश शूद्रादाशोत्तरा प्रजाः सत्त्वं रजस्तमेति दृश्यन्ते पुरुषे गुणाः कालसञ्चददास्ते वे परिवर्तन्त आत्मनि प्रभवन्ति यदा सत्त्वे मनोवृद्धीन्द्रियाणि च तदा कृतयुगं विद्या ज्ञाने तपसि यद्रुचि यदा धर्मार्थकामेषु भक्तिर्भवति देहिनां तदा त्रेता रजोवृत्तिरिति जानीह बुद्धिमान् यदा लोभस्तु सन्तोषो मानो दम्भो तमत्सरः कर्मणां चापि काम्यानां द्वापरं तद्रजस्तमः यया माया नृतं तन्द्र निद्रा हिंसावसादनां शोको मोह भयं सैन्यं स कलिस्तामसः स्मृता यस्मात् क्षत्रदृशोमर्त्या क्षत्रभाग्या महाशनः कामिनो वित्तहीनाश्च स्वरण्यश्च स्त्रियो सति दश्युत्कृष्टा जनपदा वेदा पाखण्डदूषिता राजानश्च प्रजाभक्षा शष्णोदरपरादुजा अव्रता वटवोषौ च भिक्षवश्च कुटुम्बिनः तपस्वितो ग्रामवासा न्यासनोत्यर्थलोलुपा हस्वकाया महाहारा भूरिभत्यागतयुः शश्वत्कटुकभाषण्यश्चौर्य मायूरुराजसा पणयिष्यन्ति वैक्षद्राः किराटाकूटकारिणः अनापद्यविमश्यन्ते वार्तां साधुजुगुप्सतां पदं त्यक्षन्ते नृतव्यं वृत्त्या अप्यखलोत्तमां वृत्त्यं विपन्नं पदया कौलं गाशापयस्विनी पितृभ्राते स्वज्ञातेन हित्वा सौरथसौरधा ननान्दृश्यालसंवादा दीनाः स्त्रैणा कलो नराः शूद्राः प्रतिगृह्यन्ति तपो वेशोपजीविनः धर्मं वक्ष्यन्त धर्मज्ञा अधिरुह्योत्तमासनं नित्यमद्विघ्नमनसो दुर्भिक्ष करकर्षदा निरन्ये भूतले राजन् अनावृष्टिभयातुरा वासोन्नपानशयन व्यवायस्नानवरुषणै हीनापिशचन्दर्शा भविष्यन्ति कलो प्रजा कलो काकणिकेऽप्यर्थे विगृह्यत्युक्तसौरदाः त्यक्षन्ति च प्रियान् प्राणान् हनिष्यन्ति सुखानपि न रक्षिष्यन्ति मनुजास्तविरोपितरापि पुत्रान् सर्वार्थकुशलान् क्षुद्राक्षष्णोदरं वसा कलो न राजन् जगता परं गुरु त्रिलोकनाथा नतपादपङ्कजं प्रायेणमर्त्या भगवन्तमच्युतं यक्षन्ति पाखण्डविभिन्नचेतसः यन्नामधेयं म्रियमाणातुरः पतंस्खलन्वा विवशोग्रणन् भवान् विमुक्तकर्मार्गलोत्तमां गति प्राप्नोति यक्षन्ति नतं कलो जनाः पुंसां कलिकृतान्दोषान् द्रव्यदेशात्मसम्भवान् सर्वान् हरति जित्यस्तो भगवान् पुरुषोत्तमः श्रुतो संकीर्तितो संकीर्तितोऽध्यातः पूजितश्चादृतोऽपि वा नृणां दुरोति भगवान् यस्तो जन्मायता शुभं यथा हेम्नि सदोपरिः द्रवणं यदा हन्ति धातुजम् एवमात्मगतो विष्णुर्योगी नाम शुभाशुभयं विद्यातपः प्राणनिरोधमैत्री तीर्थाभिषेकव्रतजानजप्यै नात्यन्तशुद्धिं लभतेन्द्रात्मा यथा हृदयस्ते भगवत्यनन्ते तस्मात् सर्वात्मना राजन् हृदयस्थं कुरु केशवं म्रियमाणो यवेतस्तस्मो यासि परां गतिं म्रियमाणैरविद्धेयो भगवान् परमेश्वर आत्मभावं नियत्यङ्ग सर्वात्मा सर्वसंश्रयः कलेर्दोषनिधे राजन् अस्ति एको महान् गुणः कीर्तनादेवी कृष्णस्य मुक्तसङ्गः परं व्रजेत् कृते अध्यायतो विष्णुं त्रेतायां यजतो मखै द्वापरे परिचर्यायां कलौ तदहरिकीर्तनात् जयश्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां द्वादशस्कन्धे तृतीयोऽध्यायः श्रीराधा गोविन्दचरणार्पणमस्तु कृष्णाय वासुदेवाय हरे परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः अवतारो हरेर्योऽयं कीर्तयेदन्वहं नरः संकल्पास्तस्य सिद्ध्यन्ति स याति परमां गतिम् अथ चतुर्थोऽध्याय श्रीशुकवाच कालस्ते परमाण्वादिर्दुपरार्धावधिन्नभ कथतो योगमानं च शृणो कल्पलयादपि चतुर्युगसहस्रं च ब्रह्मणो दिनमुच्यते सकल्पो यत्र मनवश्चतुर्दशविशाम्पते तदन्ते फलयस्तावान् ब्राह्मी रात्रिर्दातः त्रयोलोकायमेतत्रे कल्पन्ते प्रलया हि एष नैमित्तिकप्रोक्तो प्रलयोऽत्र विश्वशिक्षयितेऽनन्तासनो विश्वम् आत्मसात्कृत्य चात्मबोधप्रादे त्वतिक्रान्ते ब्रह्मणा परमेष्ठिना तदा प्रकृतया सप्तः कल्पन्ते प्रलयाय वै एष प्राकृतिको राजन् प्रलयो यत्र लीयते आण्डकोशस्तु सङ्घातो विघात उपसादिते पर्जन्यः शतवर्षाणि भूमौ राजन्न वर्षति तदा निरन्योन्यं भक्षमाणा चदार्दिता वयक्षयं यास्यन्ति शनैके कालेनोपद्रुता प्रजाः सामुद्रं दैहिकं भौमं रसं साम्वर्तकोरवीरश्मिभिः पिबते घोरे सर्वं नैव विमञ्चति तथा संवर्तकोवन्ये सुखसङ्कर्षणमुखोत्थितः दहत्यनिलवेगोत्थः वेगोत्थः शून्यान्
भुवि वरानत उपरि यदा समन्ताच्च शिखाभिर्वन्यसूर्ययो द्वयमानं विभात्यन्यं दग्धगोमयपिण्डव ततः प्रचण्डपवनो वर्षाणामधिकं शतं परः सांवर्तकोपाति धूम्रं खम्रजसावृतं ततो मेघकुलान्यङ्ग्य चत्रवर्ण्यान्यनेकशः शतं वर्षाणि स्पर्शन्ति नदन्तीरवधस्वने तत एकोदकं विश्वं ब्रह्माण्डपरान्तरं तदा भूमिर्गन्धगुणं गन्धगुणं ग्रसन्त्यापवदप्रत्यग्रस्तगन्ध्या तु पृथिवी प्रलयत्वाय कल्पते अपाम्रसमतो तेजस्तालीयन्तेथ नीरसा ग्रसयते स्वरूपं वायुस्तद्रहितं तदा लीयते चानिले तेजो वायो खं ग्रसते गुणं सवे वसति खमराजंस्ततश्च नवसो गुणं शब्दं ग्रसति भूतादिर्नभस्तमनुलीयते तेजसेन्द्रियाण्यङ्ग देवान् वैकारिको गुणैः महान् ग्रसत्यहङ्कारम् गुणा सत्वादयच्छतां ग्रस्तेभ्यः कृतं राजन् गुणान् कालेन चोदितं न तस्य कालावयवे परिणामादयो गुणा अनाद्यनन्दमव्यक्तं नित्यं कारणमव्ययं न यत्र वाचो न मनो न सत्त्वं तमो रजो वा महदादयो मे न प्राणबुद्धिन्द्रियदेवता वा न सन्निवेश खलु कल्पः न स्वप्नजाग्रन्न च तत्सुप्तां नखं जलं भूर्निलोऽग्निरर्क संसुप्तवच्छून्यपदप्रयुक्तं तन्मूलभूतं पदमावनन्ति लयप्रकृतको येष पुरुषाव्यक्तयोरिदा शक्त्या सम्प्रलीयन्ते व्यवसायकालभद्रता बुद्धिन्द्रियार्थरूपेण ज्ञानं भाति सदाश्रयं दृश्यात्वाभ्यतिरेकाभ्याम् आद्यन्तपदवस्तु यद्वीपश्चक्षुरूपं च ज्योतिषो न पृथक् भवेत् एवं दीखानि मात्राश्च नश्यन्यतमात्रतान् बुद्धिर्जागरणं स्वप्नः सुषुप्तिरिति चोच्यते मायामात्रमिदं राजन् नानत्वं प्रत्यगात्मनि यथा जलद्राव्यम्नि भवन्ति न भवन्ति च ब्रह्मणीदं तथा विश्वम् अवयव्यदयाप्यया सत्त्वं प्रोक्तः सर्वावयविनाम्यः विनार्थेन प्रतीयेरन् पटश्येवाङ्गतं तव यत्सामान्यविशेषेभ्यमुपलभ्येत स ब्रह्म अन्योन्यापाश्रया सर्वम् आद्यन्तपदवस्तु यद्विकारख्यायमानोऽपि प्रत्यगात्मानमन्तरा न निरूप्योस्तृणरूपेष्याच्च तत्समात्मवा न हि सत्यस्य नानात्वम् अविद्यानिति मन्यसे नानात्वं छद्रयोर्यद् ज्योतिषोर्वातयोरिव यथा हिरण्यं बहुधा समीहते निर्भिक्रियाभिर्व्यवहारवर्त्मसु एवं वचोभिर्भगवानदोक्षजो व्याख्यायते लौकिकवैदिकैर्जनैः यथा घनोर्कप्रभोर्कदर्शितो यर्कांशभूतस्य च चक्षुषस्तम एवं त्वहं ब्रह्मगुणस्तदीक्षितो ब्रह्मांशकस्यात्मन आत्मबन्धनः घनो यदार्कप्रभो विदीर्यते चक्षुस्वरूपं रविमीक्षते तदा यदा अहङ्कारोपाधरात्मनो जिज्ञासया नश्यतिर्यनो स्मरेत् यदैव मेदेन विवेकहेतुना मायामयायं करणात्मबन्धनं चत्वाच्युतात्मानुभवोऽवतिष्ठते तमाहुरात्यन्तिकमङ्गसंप्लवं नित्यदा सर्वभूतानां ब्रह्मादीनां परन्तु उत्पत्तिप्रलयावेके सूक्ष्मज्ञासं प्रचक्षते कालस्रोतो जवेनाशो ह्रियमाणस्य नित्यदा परिणामिनामवस्थाप्य जन्मप्रलयहेतव अनाद्यन्तपदानेन कालेनेश्वरमूर्तिना अवस्थानैव दृश्यन्ते व्यते ज्योतिषामिव नित्यो नैमित्तिकस्यैव तथा प्राकृतिकौर्लयः आत्यन्तिकस्य कथितः कालस्य गतिरिद्रसि एताः कुरुश्रेष्ठजगद्विधातुर्नारायणस्य अखिलसत्त्वधाम्नः लीलाकथास्ते कथता समासतः कासेन नाजोऽप्यभिधातुमीशः संसारसन्धुमदितस्तरमत्युतीशो नान्यः प्लवो भगवतः पुरुषोत्तमस्य लीलाकथारसनिसेवणवन्तरेण पुंसो भवेत् विविधदुःखदवार्तितस्य पुराणसंहितामेतां ऋषिर्नारायणोऽभ्यः नारदाय प्राप्राह कृष्णद्वैपायनाय सह सवे मह्यं महाराज भगवान् बादरायणः इमां भागवतीं प्रीतः संहितां वेदसंहिताम् एतां व्यक्षत् स्वसूत कौशभ्यो नैमिषालये दीर्घसत्रे कुरुश्रेष्ठः सम्मृष्टः सौनिका श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां द्वादशस्कन्धे चतुर्थोऽध्याय श्रीराधा गोविन्दचरणार्पणमस्तु। कृष्णाय वासुदेवाय हरे परमात्मने प्रणतः क्लेशनाशाय गोविन्दाय नमो नमः। अवतारो हरेर्योऽयं कीर्तयेदन्वहं नरः संकल्पास्तस्य सद्यन्ति स याति परमां गतिम्। अथ पंचमोऽध्याय श्रीशुकवाच अत्रानुवर्णते वीक्षणं विश्वात्मा भगवान् हरि यस्य प्रसादयोर्ब्रह्मा रुद्रक्रोधसमुद्भव त्वं तु राजन् मरिष्येति पशुबुद्धिर्ममं जहि न जाता प्राग्भूतोऽद्य देहवत्वं न तिंससि न भविष्यसि भूत्वा पुत्रपौत्रादिरूपवान् बीजाङ्कुरबद्धेहार्देव्य रक्तो यथा नलः स्वप्ने यथा सरस्येदं पञ्चत्वाद्यात्मना स्वयं यस्मात् पश्यति देहस्य तथा आत्मा योमरः घटे भिन्ने यथाकाश आकाशस्यात् यथा पुरा एवं देहमृते जीवो ब्रह्म सम्पद्यते पुनः मनस्यति वैदेहात् गुणान् कर्माणि चात्मनः तन्मनस्यते माया ततो जीवस्य संसृतिः स्नेहादिष्टानवर्त्यग्नि संयोगो यावदीयते ततो दीपस्य दीपत्वम् एवं देहकृतो भव रजसत्त्वतमोवृत्त्या जायते हेतुविनश्यति न तत्रात्मा स्वयं ज्योतिर्यो व्यक्ताव्यक्त्योपरः आकाश इव चाधारो ध्रुवोऽनन्तोपमस्तदा एवमात्मानमात्मस्थम् आत्मैवावृषं प्रभो बुद्ध्यानुमानवर्गण्या वासुदेवानुचिन्तया
चोदितो विप्रवाक्येन न त्वां दक्षति ते रक्षकः मृत्युवो नोपदक्षन्ति मृत्युना मृत्युमीश्वरम् अहं ब्रह्म परं धाम ब्रह्माहं परमं पदम् एवं समीक्षन्नात्मानम् आत्मन्याधाय निष्कले दशान्तं तक्षकं पादे लेलिहानं विशानने न द्रक्ष्यसि शरीरं च विश्वं जबृदगात्मना एतत्ते कथितं तात यथात्मा पृष्टवान्नप हरेर्विश्वात्मना चेष्टां किं भूय श्रोतुमिच्छसि श्रीमद्भागवते महापुराणे पारं संहितायां द्वादशस्कन्धे ब्रह्मोपदेशो नाम पञ्चमोऽध्यायः श्रीराधाकृष्णचरणार्पणमस्तु कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। अवतारो हरेर्योऽयं कीर्तयेदन्वहं नरः संकल्पास्तस्य सिद्ध्यन्ति स याति परमां गतिम्। ओं नमो भगवते वासुदेवाय। षष्ठोऽध्याय श्रीसूतवाच एतन्निश्चयमहिना वेदं परीक्षेद् व्यासात्मजेन निखिलात्मदशासमेन तत्पादमूलमुपसृत्य न तेन मूर्धा बद्धाञ्जलिस्तमिदमाह स विष्णुराथ राजोवाच सद्योऽस्मन् गृहीतोऽस्मि भवता कारुणात्मना श्रावितो यच्च मे साक्षात् अनादिनिधनो हरिः नात्यद्भुतमहं मन्ये महतामच्युतात्मनां यज्ञेषु तापदप्तेषु भूतेषु युधनग्रह पुराणसंहितामेतामस्रं स्म भवतो वयं यस्यां खलु तमश्लोको भगवान् अनुवर्ण्यते भगवांस्तक्षकादभ्यो मृत्युभ्यो न विभिम्यहं प्रविष्टो ब्रह्मनिर्वाणम् अभयं दर्शनं त्वया अनुजाने मां ब्रह्मन् वाचं यच्छाम्यधोक्षजे मुक्तकामाशयं चेत प्रविश्य विसृजाम्य सोन् अज्ञानं च निरस्तं मे ज्ञानविज्ञाननिष्ठया भवता दर्शितं क्षेमं परं भगवतः पदं। श्रीसुतवाच इत्युक्तस्तमनुज्ञाप्य भगवान् बादरायणे जगाम भिक्षुभिः साकं नरदेवेन पूजितः परीक्षेदपि राजर्षिरात्मन्यात्मानमात्मना समाधाय परं नद्यावस्पन्दा सूर्यथा तरु प्राकूले बर्हिष्यासीनो गङ्गाकुलोदङ्मुखा ब्रह्मभूतो महायोगी निःश्वङ्गच्छन् संशय तक्षका प्रेतो विप्राकृतेन दुसूनुना हन्तुकामो नृपं गच्छन् दर्शपति कश्यपं तं तर्पयित्वा दपिणे निर्वत्यपशारिणां द्विजरूपप्रतिच्छन्न कामरूपोदशन्नडं ब्रह्मभूतस्य राजर्षे देहो हीकरलाग्ना बभूवस्मसात् सद्य पश्यतां सर्वदेहिनां हाहाकारो महानासीत् भुविके दीक्षु सर्वदा विस्मदाय वयं सर्वे देवासुरनरादयः देवदन्दवयो नेतुर्गन्धर्वाप्सरसो जगुः बभृशो पुष्पवर्षाणि विबुधा साधुवादिनः जन्मेजय स्वपितरं श्रुत्वा तक्षकभक्षदं यथा जुहाव संक्रुद्धो नागान् सत्रे सहद्विजय सर्वसत्रे समिद्वाग्नो दह्यमानान् महोरगान् दृष्टेन्द्रं वै संविघ्नस्तक्षकशरणं ययो अपश्यस्तक्षकं तत्र राजा पारेक्षतो द्विजान् उवाच तक्षकः कस्मान्न दैव्येतोर्गृहात् गोपायाति राजेन्द्र शक्रशरणमागतं तेन संस्तम्भितः सर्पस्तस्मान्नाग्नोपतत्यसो पारेक्षते तिश्रुत्वा प्राहर्तुजदारधिः सहेन्द्रस्तक्षको विप्रा नाग्नो किमतिपात्यते तच्छ्रुत्वा जो वर्गत्वा सहेन्द्रं तक्षकं मखे तक्षकासुपदस्वेह सहेन्द्रेण मरत्वता इति ब्रह्मोदताक्षेपे स्थानादन्तर्प्रचालितः बभूव सम्भ्रान्तमधे सविमानस्तक्षकः तपतन्तं विमानेन स तक्षकमम्राट् विलोक्याङ्ग्रसप्राह राजानं तं बृहस्पति नैषस्त्वया मनुष्येन्द्र वधमरति सर्पराट् अनेन पीतममृतमथवा अजरामरः जीवितं मरणं जन्तुर्गते स्वेनैव कर्मणा राजंस्ततोऽन्यदान्यश्च प्रदाता सुखदुःखयो सर्पचौराग्निवेद्युभ्यो क्षत्रडव्याध्यभिर्नृप पञ्चत्वमृच्छते जन्तुर्भुङ्क्ता आरब्धकर्मतः तस्मात् तत्रावदं राजन् संस्थीयेताभिचारकं सर्पानागसोदग्धा जनेर्दष्टं हि वज्यते। श्रीसूतवाच इत्युक्ते स तथेत्याह मर्हषे मानयन्वच सर्पसत्रादपरतः पूजयामास वाक्पतिं शेषा विष्णुर्महामाया बाध्यालक्षणायया मुह्यन्त्यस्यैवात्मभूता भूतेषु गुणवृत्तिभिः न यत्र दम्भीत्य भयापराजता मायात्मवादे सकृतात्मवाद्भिः न यद्विवादो विविधस्तदाश्रयो मनश्च सङ्कल्पविकल्पवृत्ति यत् न यत्र सज्जं श्रेतो भयो हरः श्रेयश्च जीवस्त्रिभिरन्वितस्त्वहं तदेतदुत्सादितवाद्यपादकं निषद्य चौर्मेन् भ्रमेत् स्वयं मुनिः परं पदं वैष्णवमामनन्ति तद् यन्नेति नेति तदस्य विसृज्य दौरात्मनन्यसौरधा हृदोपगुह्या वसतं समायते एतदधि गच्छन्ति विष्णुर्यत्परमं पदम् अहं ममेति दौर्जन्यं न यशां देहगेयजम् आदिवादांस्तदीक्षेत नापमन्येत कञ्चन न चेमं देहमाश्रित्य वैरं कुर्वीत केनचित् नमो भगवते तस्मै कृष्णाय कुण्ठमेधसे यत्पादाम्बुरोहध्यानात् संहितामध्यकामिनां। श्रीशौनकोवाच पैलादिभिर्व्यासशिष्ये वेद आचार्यैर्महात्मभिः वेदाशकतदाभ्यस्त एतत् सौम्याविदेहिनः श्रीसुतवाच समातात्मनो ब्रह्मणः परमेश्वरः हृद्याकाशाद् भूर्नादो वृत्तिरोधाद् विभाव्यते यदुपासनया ब्रह्मन् योगिनो बलमात्मनः द्रव्यक्रियाकारकाख्यं धृत्वा यान्त्य पुनर्भवं ततो भूत्रिविदोङ्कारो यो व्यक्तबृहवसुराट् यत्तलिङ्गं भगवतो ब्रह्माणः परमात्मनः शृणोति इमं स्फोटं सप्तस्रोचे च शून्यकाट् येन भागव्यजते यस्य व्यक्तिराकाशात्मनः सुधाम्नो ब्रह्मणः
साक्षात् वाचकः परमात्मनः स सर्वमन्त्रोपनिषद्वेदबीजं सनातनं तस्यासं श्रेयो वर्ण आकाराद्य बृहद्भ्यः धार्यन्ते ये श्रेयो भावा गुणानामार्थवृत्त्यः ततोऽक्षरसमाम्नाय मसृजद्भगवानज अन्तःस्थोष्मस्वरस्वर्ग यश्वदीर्घादिलक्षणं तेनासो चतुरो वेदा चतुर्भिर्वदनैर्विभो सव्यातिकांसोऽङ्काराश्चातुर्होत्र विवक्षया पुत्रानध्यापयान्तास्तु ब्रह्माश्रीन् ब्रह्मकोविदान् केतु धर्मोपदेष्टार स्वपुत्रेभ्यः समाधिसन्निहिते तमे परम्परया प्राप्तास्तत्तच्छेदप्रते चतुर्युगे स्वदभ्यास्त्वा द्वापरादो महर्षिवीक्षीणाय क्षीणसत्त्वान् दुर्मेधान् वीक्षकालतः वेदां ब्रह्मर्षयोऽभ्यसन् हृदयस्थाच्युतचोदिता अस्मिन्नप्यन्तरे ब्रह्मन् भगवान् लोकभावनः ब्रह्मेशाद्य लोकपालैर्याचतो धर्मगुप्ते पराशरा सत्यवत्याम् अंशां सकलया विभो अवतीर्णो महाभागा वेदं चक्रे चतुर्विधं ऋग् अथर्वयजुसाम्नां राशिनोद्धृत्य वर्गसः चतस्रः संहिता चक्रे मन्त्रे मणिगणा एव तासां स चतुरषष्ट्यानपाहूय महामति एकैकां संहितये संहितां ब्रह्मन् एकैकस्मै ततो विभो पैलाय संहितामाद्यं बहावृचाख्यामवाचः वैशम्प्यायन संज्ञाख्यं संज्ञाय नगरदाख्यं यजुर्ग्रहणं साम्नां जयमिने प्राह तथा छन्दोगसंहिताम् अथर्वाङ्गिरसैं नाम स्वशस्याय सुमन्तमे स्वसंहितामूचे इन्द्रप्रमिते मुनिः बाष्कलाय च सोऽप्याः शिष्येभ्यः संहितां सुकां चतुर्धा विश्वबोध्याय याज्ञवल्काय भार्गव पराशराग्निमित्रे इन्द्रप्रमितदात्मवान् अध्यापयत् संहितां स्वं माण्डुकेयं ऋषिं कविं तस्य शिष्यो देवमित्र स्वभर्यादिभ्यो उचिवान् शाकल्यस्तत्सदस्वां तु पञ्चधा विश्वसंहितां वास्त्यमुद्गलशालीय गोखल्य शिष्येषुधात् जातुकर्णेषदक्षस्य सन्निरुक्तां सुसंहितां बलाकपे जपैतालविरज्येभ्यो ततो मुनिः बाष्कलीप्रतिशाखाभ्यो बालकल्याख्यसंज्ञां चक्रे बालाय निर्वज्य काशारश्चैवतां ततो बृहभ्रचा संहिता युवता एभिर्ब्रह्मर्षविरुद्धताः श्रुत्ते तच्छन्दसां व्यासं सर्वपापे प्रमुच्यते वैशम्पायन यशस्य चराकाध्यर्यवो भवन् यच्चेरुर्ब्रह्महत्याहं क्षपणं स्वगुरोर्वतां याज्ञवल्क्य तत्सस्य आहाहो भगवान् कियत् चरितेनाल्पवसाराणां चरिष्येहं सुदश्चरम् इत्युक्तो गुरुरप्याः कुपतो यायलं त्वया विप्रामन्त्र्या शिष्येण मधीतं तुजा श्रवे देवरात सदसोपेत् सर्दित्वाजुषां गणं ततो गतोत मुनियो ददृशस्तान् यजुर्गणान् यजुंसि तत्रा भूत्वा तल्लोलूपतया दधो दैत्यरीयाते यजुशाखा आसन् सुपेसला याज्ञवल्क्यस्ततो ब्रह्मन् छन्द्यांस अधि गवेशयन् गुरोरविद्यमानानि सुपदस्तेर्कवीश्वरं श्रीभाग्यवल्क्योवाच ओं नमो भगवते आदित्याखिलजगताम् आत्मस्वरूपेण कालस्वरूपेण चतुर्विधभूतनिकायानां ब्रह्मादिस्तम्भपर्यन्तानामन्तर्देशु बहिरपि चाकाश एवोपाधिनाभ्यवधीयमानो भवानेक एव क्षणलव निमेषावयवोपचित संवत्सरगणेनापामादन विसर्गाभ्यां लोकायात्रामनुभवति यदभावदर्शव सवितारस्तपत्यनुशमन महाहरं नाया विघ्नोपतिष्ठमानानाम् अखिलदुरितभृजन बीजावभर्जन भगवतः समभिधीमहि तपनमण्डलं य इह भावस्थिरचरणकराणां नजनकेतनानां मन इन्द्रियासुगणाननात्मनः स्वयमात्मान्तर्यामी प्रचोदयति य एवेमं लोकमतिकरालवदनान्धकारसंज्ञा जगरग्रहगृतं मृतकमिव विचेतन अवलोक्यानुकंप्या परमकारुणिक ईक्षेयवोत्थ्याप्या हर हरनुसवनं श्रेयसी स्वधर्माख्यात्मावस्थाने प्रवर्तयत्यवती प्रतिर्वा साधूनां भयमुदीरिण्यटिति परिताशापालैस्तत्र तत्र कमलकोशाञ्जलिभिरुपदा परिहदारणः अथ भगवास्तव चरणनलिनयोगनत्रिभुवन गुरुभिर्वन्दित मयादयामयजुकाम उपसरामीति श्रीशुद्वाच एवं सुदस भगवान् बाजरूपधरो हरिसंयजोषयातयामानि मुनयेदात् प्रसादितः यजुर्विरकरोष्याद्य दशपञ्चशतैर्विभो जगृहोर्वाच सन्ध्यस्या काण्डमाध्यन्दिनादयः जयमिने सामगस्यासि सुमन्तुस्तनयो मुनिः स्वन्वास्तु तत्सुदस्ताभ्याम् एकैकां प्रासंगतां स्वकर्मा चापि दस्यस्य सामवेदतरोर्महासहस्रसंगताभेदं चक्रे साम्नां ततो द्विजः हिरण्यनाभकौशल्य पौषण्यस्य सुकर्मणा यस्य शिष्यो जगृहतश्चान्यो आवन्त्यो ब्रह्मवित्तम उदीच्या सामगासस्य आसन् पञ्चशतानि वै पौष्याञ्जावन्त्यपयोश्चापि तांश्च प्राच्यान् प्रचक्षते लोगाक्षरमाङ्गलीकुल्य कुसितकुक्षिरेव च पौष्यञ्जशस्य जगृहुः संहितास्ते शतं कृतो हिरण्यनाभस्य चतुर्विंशतिसंहिता शिष्य ऊचे स्वस्य
शिष्यभ्य शेषा आवन्त्यात्मवाञ्जय श्रीमद्भागवते महापुराणे पादं संहितायां द्वादशस्कन्धे वेदशाखा प्रणयनं नाम षष्ठोऽध्यायः। श्रीराधाकृष्णचरणार्पणमस्तु। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। अवतार हरेर्योऽयं कीर्तयेदन्वहं नरः संकल्पास्तस्य सिद्ध्यन्ति स याति परमां गतिम्।